भुवः स्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। अभिनवा पाठावल्याः द्वितीयभागस्य द्वितीयः पाठः। द्वितीयः अकारान्तः पुल्लिङ्गः द्वितीयशब्दः प्रथमा विभक्तिः एकवचनं। पाठः अकारान्तः पुल्लिङ्गः पाठशब्दः प्रथमा विभक्तिः एकवचनं। द्वितीयः विशेषणं पाठः विशेष्यः। द्वयोः पूरणः द्वितीयः। दूसरा पाठ कीलोत्पाटी वानरः। कीलोत्पाटी नकारान्तः पुल्लिङ्गः कीलोत्पाटिन् शब्दः प्रथमा विभक्तिः एकवचनं। वानरः अकारान्तः पुल्लिङ्गः वानरशब्दः प्रथमा विभक्तिः एकवचनं। कीलोत्पाटी विशेषणं वानरः विशेष्यः। कीलम् उत्पाटितुं शीलं यस्य सः कीलोत्पाटी। कील को उखाड़ने वाला बंदर। अथैकस्मिन् जनपदे कश्चित् धनिको गृहं निर्मातुं प्रारभत। अथ अव्ययः एकस्मिन् सर्वनाम पुल्लिङ्ग एकशब्दः सप्तमी विभक्तिः एकवचनं। जनपदे अकारान्तः पुल्लिङ्गः जनपदशब्दः सप्तमी विभक्तिः एकवचनं। कश्चित् अव्ययः धनिकः अकारान्तः पुल्लिङ्गः धनिकशब्दः प्रथमा विभक्तिः एकवचनं। गृहम् अकारान्तः नपुंसकलिङ्गः गृहशब्दः द्वितीया विभक्तिः एकवचनं। निर्मातुम् अव्ययः प्रारभत प्रपूर्वक रभराभस्य धातुः लङ्लकार प्रथमपुरुषः एकवचनम्। एकस्मिन् विशेषणं जनपदे विशेष्यः। कश्चित् विशेषणं धनिकः विशेष्यः। किसी जनपद में कोई धनिक घर बनाना प्रारंभ किया। तस्मिन् कर्मणि तेन नियुक्ताः बहवः कर्मकराः। तस्मिन् सर्वनाम नपुंसकलिङ्ग तत्शब्दः सप्तमी विभक्तिः एकवचनं। कर्मणि नकारान्तः नपुंसकलिङ्ग कर्मण शब्दः सप्तमी विभक्तिः एकवचनं। तेन सर्वनाम पुल्लिङ्ग तत्शब्दः तृतीया विभक्तिः एकवचनं। नियुक्ताः अकारान्तः पुल्लिङ्गः नियुक्तशब्दः प्रथमा विभक्तिः बहुवचनं। बहवः उकारान्तः पुल्लिङ्गः बहुशब्दः प्रथमा विभक्तिः बहुवचनं। कर्मकराः अकारान्तः पुल्लिङ्गः कर्मकरशब्दः प्रथमा विभक्तिः बहुवचनं। तस्मिन् विशेषणं कर्मणि विशेष्यः। बहवः विशेषणं कर्मकराः विशेष्यः। नियुक्ताः विशेषणं। कर्म करोति इति कर्मकरः ते कर्मकराः। उसके द्वारा उस कार्य में बहुत सारे कर्मचारी नियुक्त किए गए। दारुखण्डने तक्षकाः भूमिखनने भृतकाः शिलातक्षणे आश्मिकाः भित्तिरचने लेपकाः इत्यादयः पुरुषाः निरता आसन् स्वे स्वे कर्मणि। दारुखण्डने अकारान्तः नपुंसकलिङ्ग दारुखण्डन शब्दः सप्तमी विभक्तिः एकवचनं। तक्षकाः अकारान्तः पुल्लिङ्गः तक्षकशब्दः प्रथमा विभक्तिः बहुवचनं। भूमिखनने अकारान्तः नपुंसकलिङ्ग भूमिखनन शब्दः सप्तमी विभक्तिः एकवचनं। भृतकाः अकारान्तः पुल्लिङ्गः भृतकशब्दः प्रथमा विभक्तिः बहुवचनं। शिलातक्षणे अकारान्तः नपुंसकलिङ्ग शिलातक्षणशब्दः सप्तमी विभक्तिः एकवचनम्। आश्मिकाः अकारान्तः पुल्लिङ्गः आश्मिकशब्दः प्रथमा विभक्तिः बहुवचनं। भित्तिरचने अकारान्तः नपुंसकलिङ्ग भित्तिरचनशब्दः सप्तमी विभक्तिः एकवचनं। लेपकाः अकारान्तः पुल्लिङ्गः लेपकशब्दः प्रथमा विभक्तिः बहुवचनम्। इत्यादयः इकारान्तः पुल्लिङ्गः इत्यादिशब्दः प्रथमा विभक्तिः बहुवचनं। पुरुषाः अकारान्तः पुल्लिङ्गः पुरुषशब्दः प्रथमा विभक्तिः बहुवचनं। निरताः अकारान्तः पुल्लिङ्गः निरतशब्दः प्रथमा विभक्तिः बहुवचनम्। आसन् असभुवि धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। स्वे अकारान्तः नपुंसकलिङ्ग स्वशब्दः सप्तमी विभक्तिः एकवचनं। कर्मणि नकारान्तः नपुंसकलिङ्ग कर्मण शब्दः सप्तमी विभक्तिः एकवचनं। दारुणः खण्डनं दारुखण्डनं तस्मिन् दारुखण्डने भूमेः खननं भूमिखननं तस्मिन् भूमिखनने शिलायाः तक्षणं शिलातक्षणं तस्मिन् शिलातक्षणे भित्तेः रचनं भित्तिरचनं तस्मिन् भित्तिरचने लकड़ी को फाड़ने में बढ़ई भूमि को खोदने में मजदूर पत्थर तोड़ने में पत्थर तोड़ने वाले
दीवार बनाने के लिए मिस्त्री इत्यादि पुरुष अपने अपने कार्य में निरत थे। प्रतिदिनं प्रातः स्वकार्यं ते प्रारभन्त, मध्याह्नपर्यन्तं च अविरतं परिश्रमम् अकुर्वत। प्रतिदिनम् अव्ययः, प्रातः अव्ययः, स्वकार्यम् अकारान्तः नपुंसकलिङ्ग स्वकार्य शब्दः, द्वितीया विभक्तिः एकवचनं, ते सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं, प्रारभन्त प्रपूर्वक रभराभस्य धातुः लङ् लकार प्रथमपुरुषः बहुवचनं, मध्याह्नपर्यन्तम् अकारान्तः पुल्लिङ्गः मध्याह्नपर्यन्तशब्दः द्वितीया विभक्तिः एकवचनं, च अव्ययः अविरतम् अकारान्तः नपुंसकलिङ्ग अविरतशब्दः प्रथमा विभक्तिः एकवचनं, परिश्रमम् अकारान्तः पुल्लिङ्गः परिश्रमशब्दः द्वितीया विभक्तिः एकवचनं, अकुर्वत डुक्रियकरणे धातुः लङ् लकार प्रथमपुरुषः बहुवचनं। वे प्रतिदिन प्रातःकाल अपने कार्य को प्रारंभ किए और मध्याह्न पर्यंत निरंतर परिश्रम किए। मध्याह्ने कञ्चित् कालं विश्रान्तिम् अनुभूय भोजनं चासेवन्त। मध्याह्ने अकारान्तः पुल्लिङ्गः मध्याह्नशब्दः सप्तमी विभक्तिः एकवचनं, कञ्चित् अव्ययः कालम् अकारान्तः पुल्लिङ्गः कालशब्दः द्वितीया विभक्तिः एकवचनं, विश्रान्तिम् इकारान्तः स्त्रीलिङ्गः विश्रान्तिशब्दः द्वितीया विभक्तिः एकवचनम्, अनुभूय अव्ययः भोजनम् अकारान्तः नपुंसकलिङ्ग भोजनशब्दः द्वितीया विभक्तिः एकवचनं, च अव्ययः असेवन्त शेवरि सेवने धातुः लङ् लकार प्रथमपुरुषः बहुवचनं। मध्याह्न में कुछ समय विश्रांति का अनुभव करके वे भोजन किए। पुनरेव द्विवादन समये स्वं स्वं व्यापारम् आरभ्य सूर्यास्तपर्यन्तं तमन्वतिष्ठन्। पुनः अव्ययः एव अव्ययः द्विवादन समये अकारान्तः पुल्लिङ्गः द्विवादन समय शब्दः सप्तमी विभक्तिः एकवचनं, स्वम् अकारान्तः नपुंसकलिङ्गः स्वशब्दः अकारान्तः पुल्लिङ्गः स्वशब्दः द्वितीया विभक्तिः एकवचनं, व्यापारम् अकारान्तः पुल्लिङ्गः व्यापारशब्दः द्वितीया विभक्तिः एकवचनं, आरभ्य अव्ययः सूर्यास्तपर्यन्तम् अकारान्तः पुल्लिङ्गः सूर्यास्तपर्यन्तशब्दः द्वितीया विभक्तिः एकवचनं, तं सर्वनामपुल्लिङ्ग तत्शब्दः द्वितीया विभक्तिः एकवचनम्, अन्वतिष्ठन् अनुपूर्वक स्थागति निवृत्तौ धातुः लङ् लकार प्रथमपुरुषः बहुवचनं। द्विवादनस्य समयः द्विवादनसमयः तस्मिन् द्विवादनसमये। फिर 2 बजे अपने अपने कार्य को प्रारंभ करके सूर्यास्त पर्यंत उसको किए। अथैकस्मिन् उत्सवदिने स्वाद्वन्नं भोक्तुं ते मध्याह्ने गृहमगच्छन् सर्वे कर्मकराः। अथ अव्ययः एकस्मिन् सर्वनाम नपुंसकलिङ्ग एकशब्दः सप्तमी विभक्तिः एकवचनं, उत्सवदिने अकारान्तः नपुंसकलिङ्ग उत्सवदिनशब्दः सप्तमी विभक्तिः एकवचनं, स्वाद्वन्नम् अकारान्तः नपुंसकलिङ्ग स्वाद्वन्नशब्दः द्वितीया विभक्तिः एकवचनं, भोक्तुम् अव्ययः ते सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं, मध्याह्ने अकारान्तः पुल्लिङ्गः मध्याह्नशब्दः सप्तमी विभक्तिः एकवचनं, गृहम् अकारान्तः नपुंसकलिङ्ग गृहशब्दः द्वितीया विभक्तिः एकवचनं, अगच्छन् गम्लरि गतौ धातुः लङ् लकार प्रथमपुरुषः बहुवचनं, सर्वे सर्वनामपुल्लिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं, कर्मकराः अकारान्तः पुल्लिङ्गः कर्मकरशब्दः प्रथमा विभक्तिः बहुवचनं। एकस्मिन् विशेषणम् उत्सवदिने विशेष्यः। सर्वे विशेषणं कर्मकराः विशेष्यः। उत्सवस्य दिनम् उत्सवदिनं तस्मिन् उत्सवदिने। स्वादु अन्नं स्वाद्वन्नं। वे सारे कर्मचारी एक त्योहार के दिन मध्याह्न में स्वादिष्ट अन्न खाने को घर गए। तदा समीपस्थात् वृक्षात् तत्रायातं किमपि वानरयूथम्। तदा अव्ययः समीपस्थात् अकारान्तः पुल्लिङ्गः समीपस्थशब्दः
पंचमी विभक्तिः एकवचनं। वृक्षात् अकारान्तः पुल्लिङ्गः वृक्षशब्दः पंचमी विभक्तिः एकवचनं। तत्र अव्ययः आयातम् अकारान्तः नपुंसकलिङ्ग आयातशब्दः प्रथमा विभक्तिः एकवचनं। किं सर्वनाम नपुंसकलिङ्ग किं शब्दः प्रथमा विभक्तिः एकवचनम्। अपि अव्ययः वानरयूथम् अकारान्तः नपुंसकलिङ्ग वानरयूथशब्दः प्रथमा विभक्तिः एकवचनं। समीपस्थात् विशेषणं वृक्षात् विशेष्यः। किं विशेषणं वानरयूथं विशेष्यः। समीपे तिष्ठति इति समीपस्थः तस्मात् समीपस्थात्। वानराणां यूथं वानरयूथं। तब पास में स्थित वृक्ष से वहाँ कोई बंदरों का झुंड आया। ततश्च विविधानि उपकरणानि वीक्ष्य ते मर्कटाः सकुतूहलं तान्यस्पृशन्। ततः अव्ययः च अव्ययः विविधानि अकारान्तः नपुंसकलिङ्ग विविधशब्दः द्वितीया विभक्तिः बहुवचनम्। उपकरणानि अकारान्तः नपुंसकलिङ्ग उपकरणशब्दः द्वितीया विभक्तिः बहुवचनं। वीक्ष्य अव्ययः ते सर्वनामपुल्लिङ्ग तत्शब्दः प्रथमा विभक्तिः बहुवचनं। मर्कटाः अकारान्तः पुल्लिङ्गः मर्कटशब्दः प्रथमा विभक्तिः बहुवचनं। सकुतूहलम् अव्ययः तानि सर्वनाम नपुंसकलिङ्ग तत्शब्दः द्वितीया विभक्तिः बहुवचनम्। अस्पृशन् स्पृश संस्पर्शने धातुः लङ्लकार प्रथमपुरुषः बहुवचनम्। विविधानि विशेषणम् उपकरणानि विशेष्यः। ते विशेषणं मर्कटाः विशेष्यः। उसके बाद वे बंदर अलग अलग प्रकार के उपकरणों को देखकर सकुतूहल उनको देखे। पर्यैक्षत कश्चन वानरः कुठारम् अन्यः क्रकचं तृतीयस्तक्षणीम् अपरश्च वेधनीम्। पर्यैक्षत परिपूर्वक ईक्षदर्शने धातुः लङ्लकार प्रथमपुरुषः एकवचनं। कश्चन अव्ययः वानरः अकारान्तः पुल्लिङ्गः वानरशब्दः प्रथमा विभक्तिः एकवचनं। कुठारम् अकारान्तः पुल्लिङ्गः कुठारशब्दः द्वितीया विभक्तिः एकवचनं। अन्यः सर्वनामपुल्लिङ्ग अन्यत् शब्दः प्रथमा विभक्तिः एकवचनं। क्रकचम् अकारान्तः पुल्लिङ्गः क्रकचशब्दः द्वितीया विभक्तिः एकवचनं। तृतीयः अकारान्तः पुल्लिङ्गः तृतीयशब्दः प्रथमा विभक्तिः एकवचनं। तक्षणीम् ईकारान्तः स्त्रीलिङ्गः तक्षणी शब्दः द्वितीया विभक्तिः एकवचनम्। अपरः अकारान्तः पुल्लिङ्गः अपरशब्दः प्रथमा विभक्तिः एकवचनं। च अव्ययः वेधनीम् ईकारान्तः स्त्रीलिङ्गः वेधनी शब्दः द्वितीया विभक्तिः एकवचनम्। कोई बंदर कुल्हाड़ी को, दूसरा आरे को, तीसरा रंदे को और दूसरा वेधनी का परीक्षण किए। बालकपयस्तावदुदप्लवन्त काष्ठात् काष्ठं प्रस्तराच्च प्रस्तरम्। बालकपयः इकारान्तः पुल्लिङ्गः बालकपि शब्दः प्रथमा विभक्तिः बहुवचनं। तावत् अव्ययः उदप्लवन्त उत्पूर्वक प्लुङ्गतौ धातुः लङ्लकार प्रथमपुरुषः बहुवचनं। काष्ठात् अकारान्तः नपुंसकलिङ्ग काष्ठशब्दः पंचमी विभक्तिः एकवचनं। काष्ठम् अकारान्तः नपुंसकलिङ्ग काष्ठशब्दः द्वितीया विभक्तिः एकवचनं। प्रस्तरात् अकारान्तः पुल्लिङ्गः प्रस्तरशब्दः पंचमी विभक्तिः एकवचनं। च अव्ययः प्रस्तरम् अकारान्तः पुल्लिङ्गः प्रस्तरशब्दः द्वितीया विभक्तिः एकवचनम्। बालश्चासो कपिश्च बालकपिः ते बालकपयः। छोटे बंदर लकड़ी से लकड़ी पर, पत्थर से पत्थर पर कूदे। यूथपतिः प्लवङ्गवरः पुनरर्धपाटिते दारुखण्डे निवेशितं कीलकं कुतूहलेन पर्यालोचयति स्म। यूथपतिः इकारान्तः पुल्लिङ्गः यूथपतिशब्दः प्रथमा विभक्तिः एकवचनं। प्लवङ्गवरः अकारान्तः पुल्लिङ्गः प्लवङ्गवरशब्दः प्रथमा विभक्तिः एकवचनं। पुनः अव्ययः अर्धपाटिते अकारान्तः पुल्लिङ्गः अर्धपाटितशब्दः सप्तमी विभक्तिः एकवचनं। दारुखण्डे अकारान्तः पुल्लिङ्गः दारुखण्डशब्दः सप्तमी विभक्तिः एकवचनं। निवेशितम् अकारान्तः पुल्लिङ्गः निवेशितशब्दः द्वितीया विभक्तिः एकवचनं। कीलकम् अकारान्तः पुल्लिङ्गः कीलकशब्दः द्वितीया विभक्तिः एकवचनं।
कुतूहलेन अकारान्तः पुल्लिङ्गः कुतूहलशब्दः तृतीया विभक्तिः एकवचनं पर्यालोचयति परि आङ् पूर्वक लोचरि दर्शने धातुः लट् लकार प्रथमपुरुषः एकवचनं स्म अव्ययः। यूथपतिः विशेषणं प्लवङ्गवरः विशेष्यः। अर्धपाटिते विशेषणं दारुखण्डे विशेष्यः। निवेशितं विशेषणं कीलकं विशेष्यः। यूथस्य पतिः यूथपतिः। प्लवंगेषु वरः प्लवंगवरः। अर्धं पाटितः अर्धपाटितः तस्मिन् अर्धपाटिते। दारुणः खंडः दारुखंडः तस्मिन् दारुखंडे। फिर संघनायक बंदर आधे फटे हुए लकड़ी के टुकड़े में फंसे हुए कील को कुतूहल से देख रहा था। किमिदमत्र निवेशितं किमर्थं च किमिदं। किम सर्वनाम नपुंसकलिंग किम शब्दः प्रथमा विभक्तिः एकवचनम्। इदं सर्वनाम नपुंसकलिंग इदं शब्दः प्रथमा विभक्तिः एकवचनम्। अत्र अव्ययः। निवेशितम् अकारान्तः नपुंसकलिंग निवेशित शब्दः प्रथमा विभक्तिः एकवचनं। किमर्थम् अव्ययः च अव्ययः। यहाँ यह क्या फंसा हुआ है और क्यों। कुतो वा क्षुद्रोऽयं कीलो मया न चाल्यत इति चिन्तयन् सः कपीन्द्रः प्राक्रमत महतावेशेन तं चालयितुम्। कुतः अव्ययः वा अव्ययः। क्षुद्रः अकारान्तः पुल्लिङ्गः क्षुद्रशब्दः प्रथमा विभक्तिः एकवचनम्। अयं सर्वनाम पुल्लिङ्ग इदं शब्दः प्रथमा विभक्तिः एकवचनं। कीलः अकारान्तः पुल्लिङ्गः कीलशब्दः प्रथमा विभक्तिः एकवचनं। मया सर्वनाम अस्मत् शब्दः तृतीया विभक्तिः एकवचनं। न अव्ययः। चाल्यते चलगतौ धातुः लट् लकार प्रथमपुरुषः एकवचनम् इति अव्ययः। चिन्तयन् तकारान्तः पुल्लिङ्गः चिन्तयत् शब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। कपीन्द्रः अकारान्तः पुल्लिङ्गः कपीन्द्रशब्दः प्रथमा विभक्तिः एकवचनं। प्राक्रमत प्रपूर्वक क्रमुपादविक्षेपे धातुः लङ् लकार प्रथमपुरुषः एकवचनं। महता तकारान्तः पुल्लिङ्गः महत् शब्दः तृतीया विभक्तिः एकवचनम्। आवेशेन अकारान्तः पुल्लिङ्गः आवेशशब्दः तृतीया विभक्तिः एकवचनं। तं सर्वनाम पुल्लिङ्ग तत् शब्दः द्वितीया विभक्तिः एकवचनं। चालयितुम् अव्ययः। अयं विशेषणं क्षुद्रः विशेषणं कीलः विशेष्यः। सः विशेषणं कपीन्द्रः विशेष्यः। महता विशेषणम् आवेशेन विशेष्यः। यह छोटा सा कील मेरे द्वारा किस लिए नहीं हिलाया जा रहा है, ऐसा सोचता हुआ वह बंदर बहुत आवेश से उसको चलाने के लिए समीप गया। तस्येमं पराक्रमम् अनुयायिनो यावदेक्षन्त तावत् सहसैव निर्गतः स कीलः। तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनम्। इमं सर्वनाम पुल्लिङ्ग इदं शब्दः द्वितीया विभक्तिः एकवचनं। पराक्रमम् अकारान्तः पुल्लिङ्गः पराक्रमशब्दः द्वितीया विभक्तिः एकवचनम्। अनुयायिनः नकारान्तः पुल्लिङ्गः अनुयायिन् शब्दः प्रथमा विभक्तिः बहुवचनं। यावत् अव्ययः ऐक्षन्त ईक्षदर्शने धातुः लङ् लकार प्रथमपुरुषः बहुवचनं। तावत् अव्ययः सहसा अव्ययः एव अव्ययः। निर्गतः अकारान्तः पुल्लिङ्गः निर्गतशब्दः प्रथमा विभक्तिः एकवचनं। सः सर्वनाम पुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं। कीलः अकारान्तः पुल्लिङ्गः कीलशब्दः प्रथमा विभक्तिः एकवचनम्। इमं विशेषणं पराक्रमं विशेष्यः। सः विशेषणं कीलः विशेष्यः। उसके इस पराक्रम को जैसे ही उसके अनुयायी देखे वैसे ही वह कील अकस्मात निकला। अर्धपाटिते तस्मिन् दारुखण्डे संपीडितं तस्य लाङ्गूलं चूर्णितं च अभवत्। अर्धपाटिते अकारान्तः पुल्लिङ्गः अर्धपाटितशब्दः सप्तमी विभक्तिः एकवचनं। तस्मिन् सर्वनाम पुल्लिङ्ग तत् शब्दः सप्तमी विभक्तिः एकवचनं। दारुखण्डे अकारान्तः पुल्लिङ्गः दारुखण्डशब्दः सप्तमी विभक्तिः एकवचनं। संपीडितम् अकारान्तः नपुंसकलिङ्ग संपीडितशब्दः प्रथमा विभक्तिः एकवचनं। तस्य सर्वनाम पुल्लिङ्ग तत् शब्दः षष्ठी विभक्तिः एकवचनं। लाङ्गूलम् अकारान्तः नपुंसकलिङ्ग लाङ्गूलशब्दः
प्रथमा विभक्तिः एकवचनं चूर्णितम् अकारान्तः नपुंसकलिङ्गः चूर्णितशब्दः प्रथमा विभक्तिः एकवचनं च अव्ययः अभवत् भूसत्तायां धातुः लङ्लकार प्रथमपुरुषः एकवचनम् अर्धपाठिते तस्मिन् विशेषणे दारुखण्डे विशेष्यः संपीडितं चूर्णितं विशेषणे लाङ्गूलं विशेष्यः आधे फटे हुए उस लकड़ी के टुकड़े में उसका पूंछ फंस गया और चूर्णित हुआ। तदा परमवेदनया स उच्चैः आक्रोशत् तदा अव्ययः परमवेदनया आकारान्तः स्त्रीलिङ्गः परमवेदना शब्दः तृतीया विभक्तिः एकवचनं सः सर्वनामपुल्लिङ्गः तत् शब्दः प्रथमा विभक्तिः एकवचनम् उच्चैः अव्ययः आक्रोशत् कृश आह्वाने रोदने च धातुः लङ्लकार प्रथमपुरुषः एकवचनम् परमाचासो वेदना च परमवेदना तया परमवेदना तब वह बहुत पीड़ा से ऊंचा चिल्लाया। अचिराच्च पंचत्वं गतः अचिरात् अव्ययः च अव्ययः पंचत्वम् अकारान्तः नपुंसकलिङ्गः पंचत्वशब्दः द्वितीया विभक्तिः एकवचनं गतः अकारान्तः पुल्लिङ्गः गतशब्दः प्रथमा विभक्तिः एकवचनं और शीघ्र ही पंचत्व को प्राप्त हुआ। अन्ये सर्वे वानराः तेन विभ्रान्ताः पलायिताश्च सत्वरम् अन्ये सर्वनामपुल्लिङ्ग अन्यत् शब्दः प्रथमा विभक्तिः बहुवचनं सर्वे सर्वनामपुल्लिङ्ग सर्वशब्दः प्रथमा विभक्तिः बहुवचनं वानराः अकारान्तः पुल्लिङ्गः वानरशब्दः प्रथमा विभक्तिः बहुवचनं तेन सर्वनामपुल्लिङ्ग सर्वनामनपुंसकलिङ्ग तत् शब्दः तृतीया विभक्तिः एकवचनं विभ्रान्ताः अकारान्तः पुल्लिङ्गः विभ्रान्तशब्दः प्रथमा विभक्तिः बहुवचनं पलायिताः अकारान्तः पुल्लिङ्गः पलायितशब्दः प्रथमा विभक्तिः बहुवचनं च अव्ययः सत्वरम् अकारान्तः नपुंसकलिङ्गः सत्वरशब्दः प्रथमा विभक्तिः एकवचनम् अन्ये सर्वे विशेषणे वानराः विशेष्यः दूसरे सारे बंदर उससे हड़बड़ाए और शीघ्र ही भाग गए। यदा ते कर्मकराः तत्र न्यवर्तन्त तदा तं मर्कटम् उपरतं वीक्ष्य ते अब्रुवन्। यदा अव्ययः ते सर्वनामपुल्लिङ्गः तत् शब्दः प्रथमा विभक्तिः बहुवचनं कर्मकराः अकारान्तः पुल्लिङ्गः कर्मकरशब्दः प्रथमा विभक्तिः बहुवचनं तत्र अव्ययः न्यवर्तन्त नीपूर्वक वृत्तुवर्तने धातुः लङ्लकार प्रथमपुरुषः बहुवचनं तदा अव्ययः तं सर्वनामपुल्लिङ्गः तत् शब्दः द्वितीया विभक्तिः एकवचनं मर्कटम् अकारान्तः पुल्लिङ्गः मर्कटशब्दः द्वितीया विभक्तिः एकवचनम् उपरतम् अकारान्तः पुल्लिङ्गः उपरतशब्दः द्वितीया विभक्तिः एकवचनं वीक्ष्य अव्ययः ते सर्वनामपुल्लिङ्गः तत् शब्दः प्रथमा विभक्तिः बहुवचनम् अब्रुवन् ब्रूहि व्यक्तायां वाचे धातुः लङ्लकार प्रथमपुरुषः बहुवचनं तं विशेषणं मर्कटं विशेष्यः। जब वे कर्मचारी वहां आए तब वे उस मरे हुए बंदर को देखकर बोले अव्यापारेषु व्यापारं यो नरः कर्तुमिच्छति स तत्र निधनं याति कीलोत्पाटीव वानरः। अव्यापारेषु अकारान्तः पुल्लिङ्गः अव्यापारशब्दः सप्तमी विभक्तिः बहुवचनं व्यापारम् अकारान्तः पुल्लिङ्गः व्यापारशब्दः द्वितीया विभक्तिः एकवचनं यः सर्वनामपुल्लिङ्ग यत् शब्दः प्रथमा विभक्तिः एकवचनं नरः अकारान्तः पुल्लिङ्गः नरशब्दः प्रथमा विभक्तिः एकवचनं कर्तुम् अव्ययः इच्छति इषु इच्छायां धातुः लट् लकार प्रथमपुरुषः एकवचनं सः सर्वनामपुल्लिङ्ग तत् शब्दः प्रथमा विभक्तिः एकवचनं तत्र अव्ययः निधनम् अकारान्तः नपुंसकलिङ्ग निधनशब्दः द्वितीया विभक्तिः एकवचनं याति या प्रापणे धातुः लट् लकार प्रथमपुरुषः एकवचनं कीलोत्पाटी नकारान्तः पुल्लिङ्गः कीलोत्पाटिन् शब्दः प्रथमा विभक्तिः एकवचनम् इव अव्ययः वानरः अकारान्तः पुल्लिङ्गः वानरशब्दः प्रथमा विभक्तिः एकवचनम्। जो मनुष्य न करने योग्य कार्यों को करने की इच्छा करता है वह कील को उखाड़ने वाले बंदर के समान निधन को प्राप्त करता है। इति द्वितीयः पाठः।